सर्वेभ्यो नमो नमः। भारतस्य संविधानम् उद्देशिका वयं भारतस्य जनाः भारतं सम्पूर्णप्रभुत्वसम्पन्नं समाजवादिनं सम्प्रदायनिरपेक्षं लोकतन्त्रात्मकं गणराज्यं विधातुं तस्य समस्तान् नागरिकांश्च सामाजिकम् आर्थिकं राजनीतिकं च न्यायं विचारस्य अभिव्यक्तेः आस्थाया धर्मस्य उपासनायाश्च स्वतन्त्रता प्रतिष्ठाया अवसरस्य च समतां प्राप्यते तेषु सर्वेऽपि च व्यक्तिगौरवस्य राष्ट्रस्य एकताया अखण्डतायाश्च सुनिश्चायिकां बन्धुना वर्धयितुं कृतदृढसङ्कल्पा अस्याम् अस्मदीयायां संविधानसभायाम् अद्य क्रिस्तीये नवचत्वारिंशत् अधिकं नवदशतम तमे वर्षे नवम्बर् मासस्य षड्विंशतितमे दिनाङ्के षड् अधिकं द्विसहस्रतमे विक्रम संवत्सरे मार्गशीर्षे शुक्लपक्षे सप्तम्यां तिथौ एतेन इदं संविधानम् अङ्गीकृतम् अधिनियमितम् आत्मार्पितं च कुर्महे। धन्यवादः।